जगदम्ब शिवे जय जय कामाक्षी जय जयाद्रिसुते जय जय महेश दयिते जय जय चिद्गगन कौमुदीदारे जय जय जगदम्ब शिवे जय जय कामाक्षी महिम्न पन्थानं मदन परिपन्थि प्रणयिनी प्रभुर्निर्णेतुं ते भवति यदमानोऽपि कथमः तथापि श्रीकाञ्ची विकृतिरसिके कोऽपि मनसो विभाग स्वत्पादस्तुतिविधिषु जल्पाकयति माम् गलग्राही पौरन्दरपुरवनी पल्लवरुचाम् धृतप्रातम्यानाम् अरुणमहसामादिमगुरुः समिन्दे बन्धुगस्तपत सहयुक्त्वा दिशि दिशि प्रसर्पन् कामाख्याः चरणकिरणानाम् अरुणिमा मरालीना यानाभ्यसनकलना मूलगुरवे दरिद्राणां त्राण व्यधिकरसुरोध्यानकरवे नमस्काण्डप्रौढी प्रकटनतिरस्कारपटले जनोऽयं कामाख्याः चरणनलिनाय स्पृहयते वहन्ती सैन्दूरी तरणिमवनं रामरपुरी पुरन्द्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्याः तनतटनिचोला ऋणपटी विभाण्डी कामाख्याः पदनलिनकान्तिर्विजयते प्रणम्रीभूतस्य प्रणयकलवस्त्रस्तमनसः स्मराराजे चूडाभियति गृहमेधिमकरः ययो सान्ध्यं कान्तिं वगति सुषमाभिश्चरणयोः तयो मे कामाख्या हृदयमपकन्द्रं विहरताम् ययोऽपि गायन्ते विपुतमुकुटीनां पटलिका ययोऽसौ धायन्ते स्वयमुदयभाजो भणितयः ययो दास्यायन्ते सरति जगवाद्य चरणयोः तयोर्मे कामाख्याः दिनमनुवरीवत्तु हृदयं नयन्ति सङ्कोचं सरति जरुजं दिक्परिसरे सृजन्ति लौकिक्यं नरकिरणचन्द्रातकटिता कवीन्द्राणां हृत्कैरव विलसनोद्योगजननी स्फुरन्ति कामाख्याः तरणरुचिसन्ध्या विजयते विरावै मान्दिरैः किमपि कलयन्तीव मधुरं पुरस्तादानम्बे पुरविजयिनि स्मेरवदने भयस्येव प्रौढा इति लयति या प्रेमकलह प्ररोहम् कामाख्याः चरणयुगलीका विजयते सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः स्फुरल्लाटारागं तरुणतरणिज्योतिररुणैः धृतं कान्त्यं गोभिः पितृमलमल
पदवीं रजस्तं तर्केऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकचरणम् अलभ्यं मन्दानां ददति तदा मन्दगदितां विधत्ते कामाख्याः चरणयुगमाचर्यलगतीं जटालामञ्जीर स्फुरतरुणरत्नां शुचिकरैः निषीदन्ती मध्ये नगरुचिजरीकाङ्गपयसां जगत्त्राणं कर्तुं जननि मम कामाक्षि नियतं तव चर्यां दत्ते तव चरणपादोदयुगली तुलाकोटिद्वन्द्व वणितकणिका भीतिवचसोः विनम्रं कामाक्षि विषुमरमः पाटलितयोः क्षणं विन्यासेन क्षपितसमतोर्मे ललितयोः पुनीयान्मूदानं पुरनरपुरन्द्रि चरणयोः भवानी दृह्येतां भवनि विदितेभ्यो मम मुहुः तमोव्यामोहेभ्यः तव जननि कामाक्षि चरणौ ययोर्लाक्षा बिम्बु स्फुरणधरणा दूर्जटि जटा कुटीला शोणाकं वगटिवपुरेणाङ्गकलिका पवित्री कुर्युन्नः पदगलभुव पाटलरुचः परागास्ते पाप प्रशमनधुलीना परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवसा फलन्तो ज्ञातन्वन्त्यहमगमिका माधवमुखाः फलाकामालाभिः नगकिमयीभिः परिवृते विनम्रस्वन्नारी विगचगचकालाम्बुदकुले स्फुरन्तः कामाक्षि स्फुटदलितबन्धूवसुहृदः तटिल्ले कायन्ते तव चरणपादोजकिरणाः सरागसद्वेषः प्रसृमर सरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकम् कथं कारं मातः कथय पदपद्मस्तव सदां नकानां कामाक्षि प्रकटयति कैवल्यसरणिम् जपालक्ष्मी शोणः जनित परमज्ञाननलिनी विकासव्यासङ्गो विफलित जगज्जाड्य गरिमा मनःपूर्वाद्रिम्ये तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपादो जरमणः नमस्कुर्मः प्रेङ्कन् मणिकटक नीलोत्पलमकः वयोगौरिङ्गद्भिः नगकिरणपेनैः धवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्वानलसिका वितर्कं कामाक्ष्याः सगदमरुणिं चरणयोः शिवे पाशायेदाम् अलगुनितमः कूपकुहरे दिनादिशायेदाम् मम हृदयपादोज विपिने नभो मासायेदाम् सरसकविकारीति सरिति त्वदीया
निशब्दं सृज्यन्ते नयनमिव सद्वृत्तिरुचिरैः समैजुष्टं शुद्धैः अदरमिव रम्यैः द्विजगणैः शिवे वक्षो जन्म विदयमिव मुक्ताश्रितं मे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणम् नमस्यां संसज्जन् नमुचि परिपन्थि प्रणयिने निसर्ग प्रेङ्गोल पुरलकुल